श्रीहरये नमः। दशका 61 विप्रपत्नी अनुग्रहं वृत्तं वंशस्थम्। ततश्च वृन्दावनतोऽधिदूरतो वनं गतस्त्वं खलु गोपगोकुलैः हृदन्तरे भक्ततरद्विजाङ्गना कदम्बकानुग्रहणाग्रहं वहन् ततो निरीक्ष्या शरणे वनान्तरे किशोरलोकं क्षुतिदं त्रिशाकुलम् अदूरतो यज्ञवरान् द्विजान् प्रति व्यसर्जयो दीदिवियाजनायतान् गतेष्वतो तेष्वभिधायते बिदा कुमारकेष्वोदनयाचिषु प्रभो श्रुतिस्थिरा अप्यभिनिन्युरश्रुतिं न किञ्चिदूजुच्च महीसुरोत्तमाः अनादरात् खिन्नधियो हि बालकाः समाययुर्युक्तमिदं हि यज्वसु चिरादभक्ता खलु ते महीसुराः कथं हि भक्तं त्वयि तैः समर्प्यते निवेदयध्वं गृहिणी जनाय मा दिशेयुरन्नं करुणाकुलायिमाः इति स्मितार्द्रं भवतेरितागताः ते दारगादारजनं ययाचिरे गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः चिरं धृत त्वत्प्रविलोकनाग्रहाः स्वखैर्निरुद्धा अपि तूर्णमाययुः विलोलपिञ्चं चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृदं ससीमनि स्थितं भवन्तं समलोकयन्दताः तदा च काचित् त्वदुभागमोद्यता गृहीतहस्ता दयितेन यज्वना तदैव सञ्चिन्त्य भवन्तमञ्चसा विवेश कैवल्यमहो कृतिन्यसौ आदाय भोज्यान्यनुगृह्यता पुनः त्वदङ्गसङ्गस्पृहयोज्यतीर्गृहम् विलोक्य यज्ञाय विसर्जयन्निमाः चकर्तभर्तृन्नभिक्ता स्वगर्हणान् निरूप्य दोषं निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्धतत्त्वैस्त्वमभिष्टुतो द्विजैः मरुत्पुराधीश निरुन्ति मे गदान् गोपिका जीवनस्मरणं गोविन्दा गोविन्दा नारायण अखिलगुरो भगवन्नमस्ते। दशका 62 गोवर्धनयागं वृत्तं शिखरिणी। कदाचित् गोपालान् विहितमखसम्पारविभवान् निरीक्ष्य त्वं शौर्ये मघवमदमुद्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छः को वायं जनक भवदामुद्यमैति बभाषे नन्दस्त्वां सुत ननु विधेयो मखवतः मखो वर्षे वर्षे सुखयदि सवर्षेण पृथिवी नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीव्या हि पशवः इति श्रुत्वा वाचं पितुरै भवानाह सरसं दिगेदन्नो सत्यं मखवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचिता महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते इदं तावत् सत्यं यदिह पशवो न कुलधनं तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टाः ननु धरणिदेवा क्षितितले ततस्तेऽप्याराध्याः
इति जगदिदत्वं निजजनान् भवद्वाजं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्च्छन्दो बलिमददुरुच्चैक्षितिभृते व्यदुप्रादक्षिण्यं सुभृशमनमन्नादरयुताः त्वमादशैलात्मा बलिमखिलमावीरः पुरतः अवोचच्चैवं तान् किमिह विततं मे निगदितं गिरीन्द्रो नन्मेषः स्वबलिमुपभुङ्क्ते स्ववपुषा अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तानित्युक्ताः जघृषुरखिला गोकुलजुषः परिप्रीता याताः खलु भवदुभेता व्रजजुषो व्रजं यावत्तावत् निचमखविभङ्गं निशमयन् भवन्तं जानन्नप्यधिकरजसाक्रान्तहृदयः न सेहे देवेन्द्रः त्वदुपरजिदात्मो नतिरपि मनुष्यत्वं यातो मधुभिदभिदेवेष्वविनयं विदत्ते चेनष्टः त्रिदश सदसा कोऽपि महिमा ततश्च ध्वंसिष्ये पशुभहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं सखिलमखवा दुर्मदनिधिः त्वदावासां हन्तुं प्रलयजलदानम्बरभुवि प्रहिन्वन् बिभ्राणः कुलिशमयमब्रे भगमनः प्रदस्तेऽन्यैः अन्तर्दहनमरुदाद्यैर्विकसितो भवन्मायानैव त्रिभुवनपते मोहयति कम् सुरेन्द्रक्रुद्धश्चेद् द्विजकरुणया शैलकृपयाभि अनाथं गोस्माकं नियत इति विश्वास्य पशुपा अहो किन्नायातो गिरिविदिधि संचिन्त्य निवसन् मरुद्गेहादीश प्रणुदमुरवैरिन् मम गदान् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते। दशक 63 गोवर्धनोद्धारणं वृत्तं श्लोक 1 धृतविलम्बितं श्लोक 2 to 5 मालिनी श्लोक 6 to 10 धृतविलम्बितम् ददृशिरे किल तत्क्षणमक्षत स्तनितजृम्भितकम्बितदिक्तडाः सुषमया भवदङ्गतुलाङ्गताः व्रजपतो परिवारिधरास्त्वया विपुलकरगमिश्रैः तोयदारानिपादैः दिशि दिशि पशुपाना मण्डले दण्ड्यमाने कुपितहरिकृतान्यः पाहि पाहीति तेषां वचनमजिदशृण्वन् मा बिभीतेत्यवाणी कुलैः खलु गोत्रो दैवदं गोत्रशत्रोः विहदि विहस्सरुन्द्याद् को नु वः संशयोऽस्मिन् इति सकसितवादी देव गोवर्धनाद्रिं त्वरिदमुदमुमूलो मूलतो बालदोर्भ्यां तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावद् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् धेनुगोपानदस्ताद् उपनिददत् अदत्ताः हस्तपद्मेन शैलम् भवति विद्रुतशैले बालिकापिर्वयस्यैः
अपि विहितविलासं केलिलापादिलोले सविदमिलितधेनोः एकहस्तेन कण्डूयति सदि पशुपालाः तोषमैषन्त सर्वे अतिमहान् गिरिरेष तु वामके करसरोरुहितं दरदे चिरं किमिदमद्भुतमद्रिबलम् इति त्वदवलोकिभिराकति गोपकैः अहहदाष्ट्यममुष्य वटोर्गिरिं व्यतितबाहुरसावरोभयेद् इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तगमुग्रमवर्षयद् अचलदी त्वयि देवपदात्पदं गलित सर्वजले च घनोत्करे अपहृते मरुतां पतिः त्वदभिशङ्किदधी समुपाद्रवद् शममुपेयुषि वर्षभरे तदा पशुपदेनुकुले च विनिर्गते भुवि विभो समुपाहित भूधरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षितिधरोद्धरणे तव कस्रमः इति नुदस्त्रिदशैः कमलापते गुरुपुरालय पालय मां गदाद् गोपिका जीवनस्मरणं गोविन्दा गोविन्दा नारायण अखिलगुरो भगवन्नमस्ते। दशका 64 गोविन्द पट्टाभिषेकम् वृत्तं श्लोका 1 to 9 उपजाति श्लोका 10 मालिनी आलोक्य शैलोद्धरणादिरूपं प्रभावमुच्चैस्तव गोपलोकाः विश्वेश्वरं त्वामभिमत्य विश्वे नन्दं भवज्जातकमन्वपृच्छन् गर्गोदितो निर्गतितो निजाय वर्गायता तेन तव प्रभावः पूर्वादिगस्त्वयि अनुरागेषाम् अरिदिष्टतावद् बहुमानभारः ततो वमानोदित तत्त्वबोधः सुरादिराजः सह दिव्यगव्या उपेत्य तुष्टावः स नष्टगर्भः स्पृष्ट्वा पदाब्जं मणिमौलिना ते स्नेहस्नुदैस्त्वां सुरभिः पयोभिः गोविन्दनामाङ्गितमभ्यषिञ्चत् ऐरावतोपाहृत दिव्यगङ्गापातोभिरिन्द्रोभिः च जातहर्षः जगत्त्रयेशे त्वयि गोकुलेशे तदाभिषिक्ते सति गोपवाटः नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रभेदे भवतः प्रभावाद् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतुमगापुरीं त्वं तां वारुणीं कारणमर्त्यरूपः ससम्भ्रमं तेन जलाधिपेन प्रपूजितस्त्वं प्रतिगृह्यतातम् उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यः हरिं विनिश्चित्य भवन्तमेतान् भवत्पतालोकनबद्धतृष्णान् निरीक्ष्य विष्णो परमं पदं तद् दुरापमन्यैस्त्वमदीदृशस्तान् स्फुरत्परानन्दरसप्रवाहप्रपूर्णकैवल्यमहापयोधौ चिरं निमग्ना खलु गोपसङ्काः त्वयैव भूमन् पुनरुद्धृतास्ते करवदरवदेवं देवपुत्रावतारि परपदमनवाप्यं दर्शितं भक्तिभाजा तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासि पाहि मामेभ्यः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा नारायण अखिलगुरो भगवन्नमस्ते। दशका 65 गोपी समागम वर्णनम् वृत्तं वसन्ततिलकम्
गोपीजनाय कथितं नियमावसाने मारोत्सवं त्वमथ साधयितुं प्रवृत्तः सान्द्रेण चान्द्रमहसा शिशिरीकृताशे प्रापूरयो मुरलिका यमुनावनान्दे सम्मूर्च्छनाभिरुदितस्वरमण्डलाभिः सम्मूर्च्छयन्तमखिलं भुवनान्तरालम् त्वद्वेणुनाथमुपकर्ण्य विभो तरुण्यः तत्तादृशं कमपि चित्तविमोहमापुः तागेहकृत्य निरदास्तनयप्रसक्ताः कान्दोपसेवनपराश्च सरोरुहाक्ष्यः सर्वं विसृज्य मुरलीरवमोहितास्ते कान्दारदेशमयी कान्दतनो समेताः काश्चित् निजाङ्गपरिभूषणमादधानाः वेणुप्रणादमुपकर्ण्य हृदार्धभूषाः त्वामागता ननु तथैव विभूषिताभ्यः ता एव संरुचिरे तव लोचनाय हारं नितम्बभुवि काचन धारयन्ती काञ्चीं च कण्ठभुवि देवः समागतां त्वां हारित्वमात्मजगनस्य मुकुन्द तुभ्यं व्यक्तं बभाषैव मुग्धमुखी विशेषाद् काचित् कुचे पुनरसज्जितकञ्चुलीका व्यामोहत परवधूभिरलक्ष्यमाणा त्वामाययौ निरुपमप्रणयादिभार राज्याभिषेकविधये कलशीधरेव काश्चिद्गृहात् किल निरेतुमपारयन्त्यः त्वामेव देव हृदये सुदृढं विभाव्य देहं विदूय परचित् सुखरूपमेकं त्वामाविशन् परमिमा ननु धन्यधन्याः जारात्मना न परमात्मतया स्मरन्त्यो नार्यो गता परमहंसगतिं क्षणेन तं त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते वहन् अमृतमश्रममश्नुवीय अभ्यागताभिरपितो रजसुन्दरीभिः मुग्धस्मितार्धवदन करुणावलोकी निस्सीमकान्तिजलधिस्त्वमवेक्ष्यमाणो विश्वैकहृद्य हर मे पवनेश रोगान् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।